श्री चैत्य भक्ति श्री गौतमादिपदमद्भुत पुण्यबन्ध मुद्योतिताखिलममोघमघ प्रणाशं वक्षे जिनेश्वरमहं प्रणिपत्य तथ्यं निर्वाणकारणमशेषजगद्हितार्थं जयति भगवान् हेमाम्भोज प्रचारविजृम्भिता वमरमुकुट छायोद्गीर्ण प्रभा परिचुम्बितौ कलुषहृदया मानोद्भ्रान्तः परस्परवैरिणः विगतकलुषः पादो यस्य प्रपद्यविशश्वसुः तदनु जयति श्रेयान् धर्मः प्रवृद्धमहोदयः कुगतिविपथ क्लेशाद्योऽसौ विपाशयति प्रजः परिणतनयस्याङ्गी भावात् विविक्तविकल्पितं भवतु भवतस्त्रातृत्रेधा जिनेन्द्रवचोऽमृतं तदनु जयताज्जयिनीवित्तिः प्रभङ्गतरङ्गिनी प्रभवविगमद्रव्य स्वभावविभाविनी निरुपमसुखस्ते द्वारं विघट्य निरर्गलं विगतरजसं मोक्षं देयान् निरत्ययमव्ययम् अरसिद्धाचार्योपाध्येभ्यस्तथा च साधुभ्यः सर्वजगद्वन्देभ्यो नमोऽस्तु सर्वत्र सर्वेभ्यः मोहादि सर्वदोषारि घातकेभ्यः सदा हतरजोभ्यः विरहितरहस्कृतेभ्यः पूजारेभ्यो नमो रथभ्यः शान्त्यार्जवादि गुणगण सुसाधनं सकललोकहितहेतुं शुभधामनिधातारं वन्दे धर्मं जिनेन्द्रोक्तं मिथ्याज्ञानतमोवृत लोकैकज्योतिरमितगमयोगी साङ्गोपाङ्गमजेयं जैनं वचनं सदा वन्दे भवनविमानज्योतिरव्यन्तरनरलोकविश्वचैत्यानि त्रिजगदभिवन्दितानां त्रेधा वन्दे जिनेन्द्राणां भुवनत्रयेऽपि भुवनत्रयाधिपाभ्यर्च तीर्थकर्तॄणां वन्दे भवाग्निशान्ते विभुवानामालयालिस्तः इति पञ्चमहापुरुषः प्रणुता जनधर्मवचनचैत्यानि चैत्यालयाष्टविमलां दिशन्तु बोधिं बुधजनेष्टाम् अकृतानि कृतानि चाप्रेमेय द्युतिमन्ति द्युतिमत्सु मन्दिरेषु मनुजामरपूजितानि वन्दे प्रतिबिम्बानि जगत्त्रये जनानां द्युतिमण्डलभासुराङ्ग यष्टिः प्रतिमा अप्रतिमा जनोत्तमानां भुवनेषु विभूते प्रवृत्ता वपुषा प्राञ्जलिरश्मिवन्दमानः विगतायुधविक्रिया विभूषः प्रकृतिस्थः कृतीनां जिनेश्वराणां प्रतिमः प्रतिमा गृहेषु कान्त्या प्रतिमः कल्मषान्तेऽभिवन्दे कथयन्ति कषायमुक्ति लक्ष्मीं परया शान्ततया भवान्तकानां प्रणमाम्यभिरूपमूर्तिमन्ति प्रतिरूपाणि विशुद्धये जनानां यदिदं मम सिद्धभक्ति नीतं सुकृतं दुष्कृतवर्त्मरोधितेन पटुना जनधर्म एव भक्तिर्भवता जन्मनि जन्मनि स्थिरा मे अर्हतां सर्वभावानां दर्शनज्ञानसम्पदां कीर्तयिष्यामि चैत्यानि यथा बुद्धिविशुद्धये श्रीमद्भवनवासस्था स्वयंभासुरमूर्तयः वन्दितानो विधेयासुः प्रतिमः परमां गतिं यावन्ति सन्ति लोकस्मिन्न कृतानि कृतानि च तानि सर्वाणि चैत्यानि वन्दे भूयांसि भूतये ये व्यन्तर्विमानेषु स्थेयासः प्रतिमागृहाः ते च संख्यामतिक्रान्तः सन्तु नो दोषविच्छिदे ज्योतिषामथ लोकस्य भूतये अद्भुतसम्पदः गृहा स्वयंभुवा सन्ति विमानेषु नमामि तान् वन्दे सुरतिरटाग्र
मनिच्छायाभिषेचनं यः क्रमेणैव सेवन्ते तदर्चः सिद्धिलब्धये इति स्तुतिपथातीत श्रीभृतामर्हतां मम चैत्यानामस्तु संकीर्तिः सर्वासर्वनिरोधिनी अर्हन् महानदस्य त्रिभुवनभव्यजनतीर्थयात्रिकदुरित प्रक्षालनैककारण मतिलौकिककुहकतीर्थमुत्तमतीर्थम् लोकालोकसुतत्व प्रत्यवबोधनसमर्थ दिव्यज्ञान प्रत्यहवहत्प्रवाहं व्रतशीलामलविशालकूलद्वितयं शुक्लध्यानस्तिमित स्थितराजद्राजहंसराजतमस्कृत् स्वाध्यायमन्त्रघोषं नानागुणसमितिगुप्तिसिकता सुभगं क्षान्त्यावर्तसहस्रं सर्वदया विकचकुसुम विलसल्लतिकं दुस्सह परिशहाक्य दुर्ततर रङ्गतरङ्गभङ्गुरनिकरं व्यपगतकषायफेनं रागद्वेषादिदोषशैबलरहितम् अत्यस्तमोहकर्दम मतिदूरनिरस्तमरण मकरप्रकरं वृषिवृषभस्तुतिमन्द्रोद्रेकित निर्घोष विविध विहिगध्वानं विविधतपोनिधिपुलिनं शास्त्रवसंवर्ण निर्जरा निःस्रवणं गणधरचक्रधरेन्द्र प्रभृति महाभव्य पुण्डरीकैपुरुषैः बहुभिः स्नातं भक्त्या कलिकलुषमलापकर्षणार्थममेयम् अवतीर्णवतः स्नातुं ममापि दुस्तरसमस्तदुरितं दूरं व्यवहरतु परमपावन मनन्यजय स्वभावभाव गम्भीरम् ताम्रनयनोत्पलं सकलकोपवह्निर्जयात् कटाक्षशरमोक्षहीनमविकारतोद्रेकतः विषादमदहानितः प्रहसितायमानं सदा मुखं कथयतीव ते हृदयशुद्धिमात्यन्तिकं निराभरणभासुरं विगतराग वेगोदयात् निरम्बरमनोहरं प्रकृतिरूपनिर्दोषतः निरायुधः सुनिर्भयं विगतहिंस्यहिंसाक्रमात् निरामिषस्तुतृप्तिमद्विविधवेदनानां क्षयात् मितस्थितिनखा गजं गतरजो मलस्पर्शनं नवाम्बुरुः चन्दनप्रतिम दिव्यगन्धोदयं रविन्दुकुलिशादिदिव्यबहुलक्षणालङ्कृतं दिवाकरसहस्रभासुरमपीक्षणानां प्रियं हितार्थपरिपन्थिभिः प्रबलराग मोहादिभिः कलङ्कितमनाजनो यद्भिवीक्षसो शुध्यते सदाभिमुखमेव यज्जगति पश्यतां सर्वतः शरद्विमलचन्द्रमण्डलमिवोत्थितं दृश्यते तदेतदमरेश्वरप्रचलमौलि मालामने स्फुरत्किरणचुम्बनीय चरणारविन्दद्वयं पुनः तु भगवज्जिनेन्द्र तव रूपमन्धीकृतं जगत्सकलमन्यतीर्थ गुरुरूपदोषोदयैः मानस्तम्भः सरांसि प्रविमलजलसत्खातिका पुष्पवाटी प्राकारो नाट्यशाला द्वितयमुपवनं वेदिकान्तर्ध्वजाद्यः शालः कल्पद्रुमाणां सुपरिवृतवनं स्तूपहरिम्यावली च प्राकारः स्फाटिकोत्तर नृसुरमुनिसभा पीठिकाग्रे स्वयंभुः वर्षेषु वर्षान्तरपर्वतेषु नन्दीश्वरीयानि च मन्दरेषु यावन्ति चैत्यायतनानि लोके सर्वाणि वन्दे जिनपुङ्गवानाम् अवनितलगतानां कृत्रिमानां वनभवनगतानां दिव्यवैमानिकानाम् इह मनुजकृतानां देवराजार्चितानां जिनवरनिलयानां भावतोऽहं स्मरामि जम्बूधातकी पुष्करार्धवसुधा क्षेत्रतये ये भवा
चन्द्राभोज शिखण्डि कण्ठकनक प्रारुङ्घनाम्बाजिनः सम्यक् ज्ञानचरित्रलक्षणधरा दग्धाष्टकर्मेन्धनः भूतानागतवर्तमानसमये तेभ्यो जिनेभ्यो नमः। श्रीमन्मेरो कुलान्द्रो रजतगिरिवरे शाल्मलो जम्बुवृक्षे वक्षारे चैत्यवृक्षे रतिकररुचिके कुण्डले मानुषाङ्के ईश्वाकारेञ्जनान्द्रो दधिमुखशिखरे व्यन्तरे स्वर्गलोके ज्योतिर्लोकेऽभिवन्दे भुवनमहितले यानि चैत्यालयानि देवासुरेन्द्रनरनागसमर्चितेभ्यः पापप्रणाशकर भव्यमनोहरेभ्यः घण्टाध्वजादिपरिवार विभूषितेभ्यो नित्यं नमो जगति सर्वजिनालयेभ्यः। इच्छामि भन्ते चेय भक्ति काउसगो कौ तस्सालोचयम् अहलोय तिरिलोय उड्ढलोयम्मि किट्टिमा किट्टिमानि जाने जिन चेयानि तानि सौवानि तिसु विलोयेषु भवनवास्य वानविन्तर जोयसीय कप्पवासियति चौव्यः देवा सपरिवारा दिव्येन नानेन दिव्येन गन्धेन दिव्येन अखेन दिव्येन पुष्पेन दिव्येन चूर्णेन दिव्येन दिवेन दिव्येन धूवेन दिव्येन वासेन नित्यकालम् अंचन्ति पूजन्ति वन्दन्ति नमंसन्ति अहम् अवि इह सन्तो तत् सन्तायं सया नित्यकालम् अंचेमि पूजेमि वन्दामि नमंसामि दुःखखो कम्मखो बोहिलाओ सुगैगमनं समाहि मरणं जिनगुणसम्पत्ति होवु मध्यम्।